इति प्राप्ते उच्यते न शूद्रस्य अधिकारः सम्भवति सामर्थ्याभावात् अर्थित्वं शूद्राणां सम्भवति तथापि सामर्थ्यं शूद्राणां न भवति न हि ब्रह्मस्वरूप तदुपासन प्रकारम् अजानतः तदंगभूत वेदानुवचन यज्ञादिषु अनधिकृतस्य उपासन उपसंहार सामर्थ्य संभवः। भाष्यकारस्य पंक्ति लेखन प्रक्रिया काचित् वर्तते। प्रथमतः साध्यवाचकं पदं प्रयुङ्क्ते अनन्तरं हेतुवाचकं पदं प्रयुङ्क्ते। बहुत्र इदं दृष्टम्। अनादिनिधन अविच्छिन्न संप्रदाय अविच्छिन्न संप्रदायतया अनादिनिधनत्वम् इत्यस्ति किल। तद्वत् ब्रह्मोपासन अंगभूत वेदानुवचन यज्ञादिषु अनधिकृतः सः। यतः ब्रह्मोपासन अंगभूत वेदानुवचन यज्ञादिषु अयम् अनधिकृतः। वेदानुवचनमपि ब्रह्मोपासन अंगभूतम्। संध्यावन्दनादिकम् अग्निहोत्रादिकम् नित्यनैमित्तिक कर्म वर्तते तदेव ब्रह्मोपासन अंगम् इति न मन्तव्यम्। वेदानुवचनमपि तत्र त्रैवर्णिककार्यमस्ति। प्रतिदिनं वेदानुवचनं कर्तव्यम्। वेदानुवचन यज्ञादिषु अनधिकृतः कः शूद्रः। तथैव हेतोः ब्रह्मस्वरूप तदुपासन प्रकारादिकं सः न जानाति। यदि न जानाति तर्हि सामर्थ्यं कथं भवति। सः कथं ब्रह्मोपासनम् अनुतिष्ठेत्। अस्य समाधानं पूर्वपक्षिणा किम् उक्तम्। इतिहासपुराणाभ्यां सः अवगच्छेत् इति। असमर्थस्य अर्थित्व सद्भावेपि अधिकारः न सम्भवति। असामर्थ्यञ्च वेदाध्ययनाभावात्। अतः स्पष्टीकृतम्। वेदाध्ययनमेव सर्वस्य आरम्भः। वेदाध्ययनं नास्ति चेत् तत्र विद्या नास्ति अग्निरपि नास्ति। आधानं कर्तव्यं चेदपि वेदाध्ययनम् अपेक्षितं किल। यथैव हि त्रैवर्णिकविषय अध्ययन विधिसिद्ध स्वाध्याय सम्पाद्य ज्ञानलाभेन कर्मविधयः ज्ञानतदुपायादीन् अपरान् न स्वीकुर्वन्ति तथा ब्रह्मोपासनविधयोऽपि पूर्वमीमांसाशास्त्रस्य सारः अत्र उक्तः। उत्तरक्रतुविधयः इति वदन्ति। उत्तरक्रतुविधयः नाम दर्शपूर्णमासादिक्रतुविधयः। ते क्रतुविधयः ज्ञानम् अग्निं च नाक्षिपन्ति। दर्शपूर्णमासाभ्यां स्वर्गकामो इति वाक्यमस्ति। इदं वाक्यम् अस्ति इति कृत्वा कश्चित् इच्छति, कश्चित् स्वर्गकामः दर्शपूर्णमासादिकम् अनुष्ठातुम् इच्छति। तस्य विधे अग्निर्नास्ति। अग्निर्नाम त्रेताग्निः नास्ति। अध्ययनं नास्ति। अयमेव विधिः अग्निमाक्षिपति। अयमेव विधिः विद्यामाक्षिपति। यतः तत्र विधिरस्ति अतः भवता वेदाध्ययनं कर्तव्यम्। आहिताग्नित्वं सम्पादनीयम् इति नास्ति। कुतः ते विधयः सिद्धाग्निः यः वर्तते, सिद्धविद्यः यः वर्तते तं प्राप्य चरितार्थाः भवन्ति। यदि एते विधयः अग्निं विद्याञ्च आक्षिपेयुः तर्हि शूद्रोऽपि स्वर्गकामः भवति। सः दर्शपूर्णमासः अनुष्ठातुम् इच्छति। तस्य अग्नेः विद्यायाश्च सम्पत्तिः विधिबलेनैव भवति इति कृत्वा शूद्राः अपि अधिकृताः स्युः। ज्ञायते वा। तथैव ब्रह्मोपासनम्। यथैव हि त्रैवर्णिकविषय अध्ययनविधि
त्रैवर्णिकविषयः अध्ययनविधिः तत्सिद्धः स्वाध्यायः अथवा तद्विधिसिद्धः स्वाध्यायसिद्धं स्वाध्यायसम्पाद्ये ज्ञानम् अथवा अध्ययनविधिसिद्धः स्वाध्यायः अस्माकं सिद्धान्ते अर्थज्ञानार्थम् अध्ययनं नास्ति स्वाध्यायसंस्कारार्थम् अध्ययनं हि स्वाध्यायसंस्कारः एवञ्च अध्ययनविधिसिद्धः स्वाध्यायः तेन स्वाध्यायेन सम्पाद्यं ज्ञानम् तज्ज्ञानं यस्य लब्धमस्ति कर्मविधयः ज्ञान तदुपायादीन् अपरान् न स्वीकुर्वन्ति कर्मविधयः ज्ञानं वा ज्ञानोपायं वा आदिशब्देन अध्ययनव्रत उपनयन आदि तादृश ज्ञान तदुपायादीन् कर्मविधयः न स्वीकुर्वन्ति नाम नापेक्षन्ते न आक्षिपन्ति कुतः नापेक्षन्ते त्रैवर्णिकः वर्तते सर्वं सिद्धं कृत्वा वर्तते सः तत्र विधेः किं कार्यम् अनुष्ठापकत्वं कार्यम् अनुष्ठापकत्वसिद्ध्यर्थं कश्चित् लब्धश्चेत् विधिः सार्थको भवति तथा ब्रह्मोपासनविधयोऽपि शूद्रादीन् तत्र न प्रवर्तयन्ति कुत्र तत्र वेदाध्ययने वा तदर्थज्ञाने वा न प्रवर्तयन्ति अतः अध्ययनविधिसिद्ध स्वाध्याय अधिगतज्ञानस्यैव ब्रह्मोपासन उपायत्वात् अध्ययनविधिसिद्ध स्वाध्यायेन अधिगतं यत् ज्ञानम् अत्र बहुरीः समासः नास्ति स्वाध्यायेन अधिगतं यत् ज्ञानं तदेव ब्रह्मोपासनं प्रति उपायः तादृश उपायः नास्ति इति कृत्वा शूद्रस्य ब्रह्मोपासनसामर्थ्यं नास्ति इतिहासपुराणे अपि वेदोपब्रह्मणं कुर्वती एव उपायभावम् अनुभवतः इतिहासपुराणे अपि वेदोपब्रह्मणं कुर्वती एव उपायभावम् अनुभवतः न स्वातन्त्र्येण शूद्रस्य इतिहासपुराणश्रवण अनुज्ञानं पापक्षयादिफलार्थं न उपासनार्थं शूद्रस्य इतिहासपुराणश्रवण अनुज्ञा पापक्षयादिफलार्थम् उपासनार्थं नास्ति शावये चतुरो वर्णान् कृत्वा ब्राह्मणमग्रतः इति कथनं पापक्षयार्थं तेन इतिहासपुराणश्रवणं कर्तव्यम् इति उपासने अधिकारः नास्ति अतएव इदानीन्तनकालेऽपि भागवताः शूद्राः सन्ति किल तेषां प्रपत्त्यनुष्ठाने अधिकारः नास्ति सिद्धान्तभेदः सम्प्रदायभेदः यः कोऽपि अनुष्ठाने भवतु तर्हि प्रपत्तिस्तु मोक्षोपायः इत्यत्र सम्प्रदायभेदः कोऽपि नास्ति इयं प्रपत्तिः भगवता भाष्यकारेणैव अनुष्ठिता इति एकः सम्प्रदायः सर्वेषां कृते इदानीन्तन आचार्याः स्वशिष्यार्थम् अनुतिष्ठन्ति इति अपरः सम्प्रदायः भवतु यः कोऽपि सम्प्रदायः भवतु शूद्रादीनां प्रपत्त्यनुष्ठाने अधिकारः कुतः इति चेत् प्रपत्त्यनुष्ठानं प्रपत्तिः विद्या तदनुष्ठानं त्रैवर्णिकस्य एव वर्तते इदानीं त्रैवर्णिकाः न सन्ति ब्राह्मणस्य एव तदनुष्ठाने अधिकारः वर्तते तदेव अत्र उच्यते शूद्रस्य इतिहासपुराणश्रवण अनुज्ञानं पापक्षयादिफलार्थम् उपासनार्थम् अतः शूद्रः उपायानुष्ठानं न कुर्यात् इदानीमपि वैष्णवसंशयः शूद्रः फलं लभते मोक्षं लभते तथैव
अत्र विदुरादिदृष्टान्तः पूर्वपक्षिणा उक्तः। विदुरः नास्ति, विदुरः, तुलाधारः, धर्मव्याधः, एते तु तत्र किं भवति इतिहासपुराणयोः अत्यन्तं प्रसिद्धाः उपासकाः, परन्तु ते ब्राह्मणाः न सन्ति। धर्मव्याधस्तुलाधृत् विदुर इति च ते प्राग्भवाभ्याससिद्धाः वर्णावरत्वे सम्प्राप्ताः संसिद्धिं श्रमिणी यथा इति अयं श्लोकः अधिकरणसरावली व्याख्याने उपात्तः। धर्मव्याधस्तुलाधृत् विदुर इति च ते प्राग्भवाभ्याससिद्धाः इति अधिकरणसरावली। अत्रैव अधिकरणे अधिकरणसरावली एतद्भाष्य अनुसारिणी भवान्तर अधिगत ज्ञान अप्रमोषात् ज्ञानवन्तः विदुरः महान् धर्मिष्ठः ब्रह्मज्ञानी, सः केवलं ज्ञानमात्रेण ब्रह्मोपासनम् अनुष्ठाय मुक्तः किल इति प्रश्नः। समाधानं तस्य ब्रह्मज्ञानं नित्यनैमित्तिककर्मान्वितमेव वर्तते। तच्च नित्यनैमित्तिककर्म इदानीं नानुष्ठितं, भवान्तरे जन्मान्तरे अनुष्ठितं। तेन ब्रह्मोपासनं सिद्धं, दर्शनसमानाकारज्ञानं जातं, अनन्तरं प्रारब्धकर्म पर्यन्तं यावन्न विमोक्ष्ये अथ सम्पत्स्ये, यावन्न विमोक्ष्ये अथ सम्पत्स्ये इत्युक्तं किल। यावन्न विमोक्ष्ये अथ सम्पत्स्ये इति श्रुतौ उक्तं किल। तस्य शरीरपातमात्रम् अन्तरायः इति। तत्र शरीरपातमात्रं प्रतीक्ष्य, शरीरपातमात्रं प्रतीक्ष्य विदुरादयः तिष्ठन्ति, परन्तु ज्ञानिनः ते तदेव उच्यते भवान्तराधिगत ज्ञान अप्रमोषात् ज्ञानवन्तः। अप्रमोषो नाम अभावाभावः, ध्वंसाभावः। भवान्तरे अधिगतं ज्ञानम् अनुवर्तते। प्रारब्धकर्मवशाच्च ईदृशजन्मयोगिनः इति तेषां प्रारब्धं वर्तते। तत्र प्रारब्धं तस्मिन्नेव शरीरे गच्छति। शरीरत्रयं वा तत्र दत्त्वा अनन्तरं विनश्यति ब्रह्मज्ञानिनः। तद्विषये वयं कथं वक्तुं शक्नुमः? प्रपत्त्यनुष्ठाने तु एवं प्रार्थ्यते, एतद्देहावसाने वा त्वत्पादं प्रापय स्वयम् इति। यथा प्रार्थनं प्रपत्तिः फलदायिनी, परन्तु ब्रह्मोपासनं तादृशं नास्ति। ब्रह्मोपासनं यदा सिद्धं भवति, दर्शनसमानाकारं भवति, तदानीं सञ्चितकर्म सर्वं नश्यति। प्रारब्धकर्म अवशिष्टं वर्तते। तत्प्रारब्धकर्मवशात् एकं द्वे त्रीणि कति वा जन्मानि भवेयुः तस्मै इति वयं न जानीमः। आप्रयाणमरणपर्यन्तम् इत्यर्थः। तर्हि तस्मिन् जन्मनि विदुरेण न कर्मात्मकर्मः न कृतः अथवा यज्ञादिकं न कृतम्। आप्रयाणात् तत्रापि दृष्टम् इत्यस्ति किल। आप्रयाणात् उपासनम् अनुवर्तनीयम् इत्यर्थः। उपासनं कर्तव्यम् इत्यर्थः। उपासनं कर्तव्यं। तत्र आप्रयाणात् उपासनं कर्तव्यं चेत् अत्रैव मम अभिप्रायः एवं वर्तते। तदधिकम् उत्तरपूर्वाभ्योरश्लेषणाशौ इति सूत्रं भगवता प्रणीतं बादरायणेन। तदधिगमे उपासना अधिगमे उत्तरपूर्वाभयोः अश्लेषविनाशौ भवतः, नाम पापानि गच्छन्ति सामान्यतः।
तत्र प्रारब्धकर्ममात्रम् अनुवर्तते। यदि ब्रह्मोपासनसिद्धौ सर्वं नश्यति तर्हि उपासनं तस्य निष्पन्नमेव। उपासनं निष्पन्नमेव। उपासने निष्पन्ने प्रारब्धकर्म अनुवर्तते इति कृत्वा तेन प्रतीक्षा क्रियते। परन्तु यावत्पर्यन्तं प्रारब्धकर्म अनुवर्तितं वर्तते तावत्पर्यन्तम् उपासनस्य अनुवृत्तिः कर्तव्या। आप्रयाणात् तत्रापि दृष्टम् इति, तत्रापि दृष्टम् इत्येतत् दृष्टम् इति न श्रुतम् इत्यर्थः। दृष्टिशब्दः तु श्रुतौ प्रवर्तते किल। यावन्नियमोक्ष्य असम्पत्स्ये इति श्रुतिरेव तत्र उपात्ता। अत्र तु केचित् एवं वदन्ति आप्रयाणात् तत्रापि दृष्टम् इत्युक्तत्वात् तावत्पर्यन्तमेव उपासनं मोक्षसाधनम्। तत्र उपायस्य परिपूर्तिः तावत्पर्यन्तमेव। उपायस्य परिपूर्तिः तावत्पर्यन्तम् अनुष्ठानं क्रियते चेत् उपायस्य परिपूर्तिः इति केचित् वदन्ति। मम तु अभिप्रायः एवं वर्तते, उपासनं स्यात् ध्रुवानुस्मृतिः सम्भवात् निर्वचनाच्च दर्शनात् निर्वचनाच्च सम्भवात् दर्शनात् निर्वचनाच्च अनन्तरं सेवनत्वात् उपास्तिः तत्त्वमुक्ताविलापे उपासनमेव मोक्षसाधनमिति भगवता तत्र किं भवति वाक्यकारादिना भाष्यकारेण आचार्यैश्च उपासनं मोक्षसाधनम्। उपासनं कदा निष्पद्यते तदधिगमे इत्यत्र उपासना अधिगमे इति दर्शनसमानाकारापन्न दर्शनसमानाकार उपासना दर्शनसमानाकार ज्ञानाधिगमे इत्यर्थः सर्वेषां सम्मतः। अश्लेषविनाशो तत्र उक्तो, परन्तु प्रारब्धकर्मनाशः न उक्तः। प्रारब्धकर्मनाशपर्यन्तं तत्र प्रतीक्षा कर्तव्या। प्रारब्धकर्मनाशपर्यन्तं प्रतीक्षा कर्तव्या। एवञ्च उपासनं तु निष्पन्नं, फलं प्रति प्रतीक्षा भवति। शास्त्रेण तथा प्रतीक्षा उक्ता वर्तते। प्रारब्धकर्मावधिकः उपासितुः इति अस्य सारे प्रयोगः। प्रारब्धकर्मपर्यन्तम् उपासिता तत्र प्रतीक्षां कुर्यात् इत्यस्ति। एवञ्च प्रतीक्षां कुर्यात् इति अस्ति इति कथनात् उपासनं तु निष्पन्नमेव, मोक्षसाधनं तु निष्पन्नमेव। शास्त्रेण प्रतीक्षा उक्ता प्रारब्धकर्मनाशपर्यन्तम् इति मम भाति। अन्यथा एवं नोच्यते चेत् तावत्पर्यन्तं स्थित्वा तदनन्तरमेव उपायनिष्पत्तिः, तदनन्तरमेव मोक्षसाधनं निष्पन्नं, मोक्षसाधनं तदनन्तरमेव निष्पन्नम् इति चेत् अव्यवस्थितं स्यात्। कस्यचित् पुरुषस्य एकजन्म अनन्तरं, कस्यचित् पुरुषस्य जन्मद्वयानन्तरम् इति स्यात्। अत्रापि अव्यवस्था वर्तते खलु। उपासनं कदा निष्पद्यते को वा जानाति। तदन्यदेतत् उपासनं निष्पन्नं चेत् मोक्षसाधनं निष्पन्नमेव। तत्र कश्चित् अवधिरुक्तः शास्त्रेण उक्तः इति कृत्वा स्वीकर्तव्यम् इति मम अभिप्रायः। परन्तु अन्येषु विप्रतिपद्यन्ते, तथा नास्ति। आप्रयाणात् तत्रापि दृष्टम् इत्युक्तत्वात् तावत् तदनन्तरमेव तदनन्तरमेव तत्र उपायस्य निष्पत्तिः इति वदन्ति। तत्र द्रष्टव्यमस्ति। तत्र एतत् सर्वम् अपेक्षितम् इति वदामः। हेतुस्तु सिद्धः। तत्र उदाहरणम् उच्यते। दर्शपूर्णमासे यागः क्रियते।
प्रधानयागाः षड्यागाः कृताश्चेत् साधनं निष्पन्नं वा न वा? साधनं निष्पन्नं वा न वा? न तदनन्तरमपि उत्तर अङ्गानि कानिचित् वर्तन्ते। पत्नीसंयाजः सुष्टकृत् इत्यादिकं वर्तते। तत्सर्वं यदि न क्रियते तदानीं स्वर्गो भवति वा इति कश्चित् पृच्छति। तर्हि तदानीमेव साधननिष्पत्तिरिति कश्चित् वदति वा? तथा न वदति। तत्र दर्शप्रधानयागः साधनं वर्तते। पूर्वोत्तराङ्गसहितः प्रधानयागः स्वर्गसाधनम् इति स्वीक्रियते। तद्वत् आप्रयाणादनुवर्तनीयत्वं विद्यायाः उक्तं तद् उत्तराङ्गं वर्तते। हेतुनिष्पत्तिस्तु जाता इति मम भाति। हेतुनिष्पत्तिस्तु जाता आप्रयाणात् तत्रापि दृष्टमिति। अन्यथा किमर्थम् अयं प्रश्नः जातः? आप्रयाणादम् अनुवर्तनीयमिति किमर्थं वदति सः? किमर्थम् अयं प्रश्नः जातः सूत्रे? इदं किमर्थं वक्तव्यं? यदि तदानीमेव ब्रह्मोपासनं मोक्षसाधनं भविष्यति चेत् सः तदानीम् उपायनिष्पत्तिर्न जाता इति कृत्वा तावत्पर्यन्तं स्वयमेव करिष्यति। आप्रयाणादनुवर्तनीयमिति सूत्रकारः किमर्थं वदति? उपासनं निष्पन्नं साधनं निष्पन्नं तर्हि कुतः मोक्षः न भवति इत्युक्ते उत्तराङ्गं किञ्चिदस्ति। प्रारब्धकर्म पर्यन्तं भवता स्थातव्यमेव वर्तते, प्रतीक्षा कर्तव्या वर्तते। तस्मिन् काले विद्यायाः अनुवर्ति कर्तव्या। न केवलं तत्र यदि साधनमेव न पूर्णमित्युच्यते तर्हि का कथा विदुरादीनां विषये? विदुरादीनां साधनं पूर्णं, विद्यामात्रं ते अनुवर्तयन्ति। वर्णावरत्वे अवरवर्णे स्थित्वा ते विद्यामात्रम् अनुवर्तयन्ति। यदि उपासनमेव न निष्पन्नं, साधनमेव न निष्पन्नं तर्हि विदुरादीनां मोक्षः कथं भवति? अस्मिन् अवरे वर्णे तत्र साधनसप्तक अनुगृहीतत्वं तेषाम् उपासनस्य नास्ति किल इति मम भाति। वर्णाश्रमधर्मानुष्ठानमपि आप्रयाणात् कर्तव्यमेव उत उपासनमात्रं? वर्णाश्रमधर्मानुष्ठानं यदि सः ब्राह्मणः भवति तद् कर्तव्यं, सः करिष्यति एव। सः यदि ब्राह्मणः भवति सः करिष्यति एव। विदुरस्य विषये वर्णाश्रमधर्मानुष्ठानं तु उभयथा कर्तव्यमस्ति। अत्र विनियोगपृथक्त्वतः इति आचार्यैः उक्तं सिद्धसारे। तत्र विनियोगपृथक्त्वता इति भाष्यकारेण उक्तं। तत्र विनियोगपृथक्त्वता इति तत्र अस्ति। तत्र किं भवति? अयं तु ब्राह्मणः, अयं क्षत्रियः, अयं वैश्यः, अतो हेतोः सः नित्यनैवति कर्मानुष्ठानम् अवश्यं करिष्यत्येव। ब्रह्मोपासकः वर्तते किल, सः तदर्थं पुनः न करिष्यति। तदेव विनियोगपृथक्त्वतः इत्यस्ति। यदि अहं ब्राह्मणः, अहं ब्रह्मोपासकः, ब्राह्मणत्वहेतोः मया अग्निहोत्रादीनि कर्तव्यानि किल? ब्रह्मोपासनार्थं मया पुनः अग्निहोत्रादीनि कर्तव्यानि वा? न, कालः नास्ति। अग्निहोत्रस्य कश्चित् कालः वर्तते, दशपूर्णमासे इष्टे कश्चित् कालः वर्तते, सन्ध्यायाः कश्चित् कालः वर्तते। तस्मिन् काले कार्यद्वयं कथं कर्तुं शक्यते? एकमेव वर्णाश्रमनिमित्तकं कर्म ब्रह्मोपासनार्थं भविष्यति। अतः ते करिष्यन्ते एव। विदुरादयस्तु न कुर्वन्ति किल, विदुरादयस्तु न कुर्वन्ति।
अतः ब्रह्मोपासनमेव अनुवर्तनीयं भवति। अनुवर्तिः उत्तराङ्गं वर्तते। ब्रह्मोपासनस्य साधनं तु सिद्धम् इति मम भाति। यत्तु संवर्गविद्यायां शुश्रूषोः इति। इदानीं भाष्यकारः संवर्गविद्याप्रकरणम् आश्रित्य तत्र शूद्रशब्दः वर्तते, अतः शूद्रस्य अधिकारः वर्तते एव इति शङ्कां समादधति भाष्यकारः। कथम् इति चेत् संवर्गविद्यायां शुश्रूषोः शूद्रेति सम्बोधनं शूद्रस्य अधिकारं सूचयति। सम्बोधनम् इति सामान्यप्रयोगः, सम्बुद्धिः इति स्यादिति न प्रष्टव्यम्। सम्बोधनम् इत्यपि भाष्यप्रयोगः अनुचितः नास्ति। एकवचनं सम्बुद्धिः इत्यस्ति, शूद्रेति सम्बुद्धिः इति किल स्यात्, सम्बोधनमिति कथम् उक्तं भाष्यकृता इति न प्रष्टव्यम्। सम्बोधनमिति पारिभाषिकशब्दः वैयाकरणानाम् एकवचनभिन्नविषये, एकवचनं सम्बुद्धिः इति। परन्तु सम्बोधनशब्दः योगेन एकवचने भवति, अतः अत्र प्रयोगे प्रश्नः न कर्तव्यः। कथं तत्र शूद्रेति आमन्त्र्य सः ब्रह्मोपासनं तस्मै उपदिष्टवान् रैपुः इति प्रश्नः। तत्र उच्यते शुगस्य तदनादरश्रवणात् तदाद्रवणात् सूच्यते। शुक् अस्य ज्ञानश्रुतेः शुश्रूषोः पौत्रायणस्य, पौत्रायणः नाम किं भवति, तस्य वंशनिर्देशः। पौत्रायणस्य ज्ञानश्रुतेः ब्रह्मज्ञानवैकल्येन हंसोक्त अनादरवाक्यश्रवणात् इति। अयं पौत्रायणः ज्ञानश्रुतिः राजा ब्रह्मज्ञानविकलः, अतः हंसः तत्र ऋषिरेव हंसरूपताम् आपन्नः अनादरं कृतवान्। तद् अनादरवाक्यश्रवणात् शुक् अस्य तद् अनादरश्रवणात्, हंसोक्त अनादरश्रवणात् तदाद्रवणात्, तदा द्रवणादिति अथवा आद्रवणादिति वा भवतु, तदा तदानीमेव आद्रवणात् वेगेन धावनं कृतम्। सूच्यते हि रैक्वस्य सकाशं प्रति आद्रवणात् शुक् अस्य सञ्जाता इति सूच्यते। सूत्रार्थः दृश्यताम्। शुक् अस्य तद् अनादरश्रवणात् तदाद्रवणात् सूच्यते हि इत्यस्ति। तत्र तच्छब्दः वर्तते तदाद्रवणात् इत्यत्र। तदाद्रवणात् इत्यत्र तदा इति छेदः। तत्र संवर्गविद्यायां किमुक्तम्, ज्ञानश्रुतिः तत्र ब्रह्मज्ञानविकलः हंसरूपम् आपन्नेन ऋषिणा अनादरवाक्यं तेन श्रुतम्, श्रावितम्, अनादरवाक्यं श्रावितम्। तेन तदैव सः ऋषिं प्रति वेगेन गतवान्। अनेन किं सूच्यते, तस्य शुक् सूच्यते इति।
शुक अस्य तदनादर श्रवणात् तदाद्रवणात् सूच्यते हि इति सूत्रम्। एवम् अन्वयः। अस्य शुक शोकः तदनादर श्रवणात् तदैव रैकं प्रति आद्रवणात् सूच्यते इति। हि शब्दः वर्तते। हि यतः शुक अस्य तदनादर श्रवणात् तदाद्रवणात् सूच्यते, अतः सः शूद्रेति आमन्त्र्यते इति वक्तव्यम्। सः शूद्रेति आमन्त्र्यते। कुतः? अस्य शुक तदनादर श्रवणात् नाम तत्कर्तृक अनादर श्रवणात् इत्यर्थः। तत्कर्तृक अनादर वाक्य श्रवणात् तदैव आद्रवणात् सूच्यते इति। शोचतीति शूद्रः अस्ति। शोचतीति शूद्रः। शुचेः दश्च इति रक्प्रत्यये धातोश्च दीर्घे चकारस्य च दकारे शूद्र इति भवति इति अत्र रूपं निर्दिष्टं वर्तते। शुचेर्दश्च इति सूत्रं प्रक्षिप्तम् इति केचित् वदन्ति। शुचेर्दश्च इति सूत्रं प्रक्षिप्तम् इति केचित् वदन्ति। तत्र उपनिषद्भाष्यकारे उच्यते अस्य सूत्रस्य धातुवृत्तौ शूद्रशब्द व्युत्पादन अवसरे उदाहृतत्वात् प्रक्षिप्तत्वं वदन्तो निराकृता। तत्र अनादर श्रवणात् तदाद्रवणात् इत्यस्ति किल। अनादर श्रवणजन्य तदाद्रवण इह विवक्षितम्। तदाद्रवणम् अनादर वाक्य श्रवणजन्यम्। तेन तस्मात् अस्य शुकु जाता इति सूच्यते इति सूत्रार्थः। अत्र ज्ञापक हेतौ पंचमी इत्यपि अत्र उच्यते। पश्यन्तु, शुचेः दश्च इति आद्रवणात् सूच्यते इति सूचना एव अन्वयः। तदाद्रवणात् सूच्यते एवं तर्हि सूचने अन्वयति चेत् किमर्थं ज्ञापकपञ्चमी आवश्यकम्? ज्ञापनांश धातुः एव लब्धः। सूच्यते इत्यत्रैव कार्यकारणयोर्द्वयोरपि लिङ्गविधया ज्ञापकत्वसम्भवेन हेतुत्वसम्भवात् सूत्रे ज्ञापकहेतौ पंचमी इति भावप्रकाशिता। ततश्च अनादरश्रवण आद्रवणरूपलिङ्गाभ्यां कार्यकारणरूपाभ्याम् अनादरश्रवणं कारणं तत्कार्यम् आद्रवणम् ताभ्यां लिंगाभ्यां ज्ञायमाना शुक उच्यते कि पदाभावे ज्ञायमाना शुक इति न जायमाना। आद्रवणात् न जायते, ज्ञायते एव। ज्ञायते सत्यं। तेन किं पृच्छ्यते?
सूच्यते इति अस्ति किल। तत्पूर्वमेव आद्रवणा शुक् न जातः, आद्रवणा शुक् अस्ति इति ज्ञातः। तदेव सूच्यते इति पदेनैव ज्ञाप्यते। आद्रवणजन्य सूचना विषयः शुक् इत्येव आद्रवणजन्येन आद्रवणजन्य सूचना विषयः शुक्, आद्रवणजन्य सूचना विषयः आद्रवणेन अस्माकं सूचना जाता। किं यावत्तम् आद्रवणेन शुक् न जातः इति तथा नास्ति। पञ्चमी ज्ञापक हेतौ पञ्चमी इति कथनं युक्तमेव। सूच्यते इत्यस्य कोऽर्थः ज्ञानविषयत्वमर्थः। तद्हेतुभूतज्ञानं पञ्चम्या लक्षणीयं किल। लक्षणाक्रियते वा इत्येताम् आद्रवणज्ञानं श्रवणमेव ज्ञानरूपमेव तथा नास्ति भो। आद्रवण ज्ञानजन्य सूचना विषय इति किल वक्तव्यम्। आद्रवणजन्य सूचना नास्ति किल। आद्रवणस्य ज्ञापकत्वं वक्तव्यं किल। आद्रवणज्ञानं हि सूचकम्। धूमज्ञानं हि वह्नेः ज्ञानस्य हेतुः। वह्निज्ञानं प्रति धूमज्ञानं हि हेतुः। धूमः वह्निज्ञानसूचना हेतुः किल। अतः ज्ञापकहेतुः इति। तत्र शुचेर्दश्च इति रप्रत्ययः इत्यस्ति तत्र पाठः। तत्र कः अस्ति उभयमपि अस्ति अत्रापि। तत्र उणादिसूत्रमिदं धातोः दीर्घः भवति। धातोः दीर्घः नाम शू इति भवति। अनन्तरं चकारस्य दकारः भवति। चकारस्य दकारः केन सूत्रेण भवति। चकारस्य दकारः कवर्गे भवति किल। दकारः कवर्गे भवति। चकारस्य दकारे चवर्गः तावत् चवर्गे भवति। चोः कुः भवति। दकारः कथं भवति। अत्र लिखितमस्ति सूत्रप्रकाशिकायां। रक् प्रत्ययः प्रकरणसिद्धः चकाराकृष्टः अमितम्योः दीर्घश्च सूत्रे दीर्घश्चेत्यंशः अनुवर्तते इति भावः इति तावत्पर्यन्तम् उक्तम्। दकारः कथं भवति। अतः शोचितत्वमेव अस्य सूत्रशब्दप्रयोगेण सूच्यते इति। चकारस्य च दकारे इति प्रसिद्धं सूत्रं किञ्चित् वर्तते। तत्र शू इति भवति। अनन्तरं धातोश्च दीर्घे शू इति भवति। अनन्तरं शूद्र इति किल भवति। शूच्र इति भविष्यति। तत्र सूत्रमस्ति शूद्र इति स्थाने। प्रसिद्धं मया न स्मर्यते इदानीं। जष्भावः कथं भवति। रेफे परे चकारस्य दकारः भवति। तत्र सूत्रं प्रसिद्धमस्ति। शूच्र इति प्रयोगः न भवति। कुत्रापि च्र इति प्रयोगः दृष्ट्वा वा। च्र इति प्रयोगः अति स्वल्प। च्र इति प्रयोगः नास्ति। इतः परं तत्र तां कथां श्रावयेत्। जानश्रुति किल बहुत्रायण बहुद्रव्यप्रदः बहुवर्णप्रदश्च बभूव इति।